इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः दिव्यानन्द झा। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी प्रावोचत् यत् भारते कोरोना महामार्याः प्रभावि नियन्त्रणात् कस्याश्चित् महत्याः विभीषिकातः मानवता रक्षिता। केन्द्रीयाय व्यय पत्रक सत्रम् अद्य संसदि प्रारप्स्यते। अपि च देशे अधुनावधि प्रायः 55,000+23,00,000 जनेभ्यः कोविड प्रतिरोधि सूच्यौषधं प्रदत्तम्। देशे कोविड रोगिणां स्वस्थतायाः प्रतिशतता प्रवर्ध्य 97.94%। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अवधेयं यत् औषधम् अपि समवधानता अपि। वार्ताः विशदीकृत्य, प्रधानमन्त्री नरेन्द्र मोदी प्रावोचत् यत् भारते कोरोना महामार्याः प्रभावि नियन्त्रणात् कस्याश्चित् महत्याः विभीषिकातः मानवता रक्षिता। दृश्य श्रव्य संवाद तन्त्र माध्यमेन ह्यः सायं विश्वार्थिक मञ्चस्य दावोस संवाद सम्मेलनं सम्बोधयन् श्रीमोदी अवादीत् यत् नैकविधान् सन्देहान् सम्मुखीकुर्वत् भारतं कोविड ऊनविंशति महामारीं विरुध्य समग्र शक्त्या निर्णायक रूपेण च अयुध्यत। तेन उक्तं यत् जनतया सह सम्भूय अस्माभिः समुचित रणनीतिः रचिता, कोविड सम्बद्ध स्वास्थ्य सौविध्यानि च विकासितानि। अपि च भारतेन विश्वस्य बृहत्तम सूच्यौषधाभियानम् अपि सुष्ठु संचालितम्। अल्पकाले एव 20,00,000+ स्वास्थ्यकर्मिभ्यः सूच्यौषधम् अपि प्रदत्तम् अस्माभिः। प्रधानमन्त्री अवादीत् यत् भारतेन विकसितैः सूच्यौषधैः विश्वस्य अन्येऽपि देशाः लाभान्विताः भविष्यन्ति। श्रीमोदी प्रावोचत् यत् भारतेन महामारी काले अपि जनेभ्यः आजीविकाः उपालम्भिताः। अपि च भारतम् आत्मनिर्भरतायाः लक्ष्यं प्रति अनारतम् अग्रेसरति। तेनोक्तं यत् भारतेन साम्प्रतिक महामारी कालेऽपि परिष्कारान् नवाचाराञ्च अभिलक्ष्य नैके पदक्षेपाः विहिताः। एतदर्थं नैकाः योजनाः प्रकल्पिताः। केन्द्रीयाय व्यय पत्रकं संसदि फेब्रुवरी मासस्य प्रथमे दिनांके प्रस्तोष्यते। आय व्यय पत्रक सत्रं संसदि अद्य प्रारप्स्यते। सत्रस्य आरम्भः राष्ट्रपतेः रामनाथ कोविन्दस्य अभिभाषणपूर्वकं भविष्यति। एतत् भारतीयेतिहासस्य प्रथमम् आयव्यय पत्रकं भविष्यति, यद्धि पत्रविहीनं भविष्यति। कोविड महामारीम् अभिलक्ष्य राज्यसभायाः कार्याणि प्रातः 9 वादनतः 2 वादनं यावत्, अपि च लोकसभायाः कार्याणि सायं 4 वादनतः 9 वादनं यावत् भविष्यन्ति। आयव्यय पत्रक सत्रकस्य प्रथमो भागः 15 दिनांके पूर्णतां यास्यति। अत्र 12 उपवेशनानि भविष्यन्ति। अस्य आयव्यय पत्रक सत्रस्य द्वितीयो भागः मार्च मासस्य 8 दिनांकात् आरभ्य एप्रिल मासस्य 8 दिनांक पर्यन्तं प्रचलिष्यति, यत्र 21 उपवेशनानि आयोजयिष्यन्ते। अत्रान्तरे लोकसभा राज्यसभयोः कार्यजातं सुष्ठुतया सम्पादितं भवेत् इत्येतत् सुनिश्चेतुं प्रशासनेन शनिवासरे सर्वदलीयं सम्मेलनमेकम् आकारितमस्ति। अधुनावधि देशे प्रायः 55,000+23,00,000 जनेभ्यः कोविड प्रतिरोधि सूच्यौषधं प्रदत्तम्। अत्रान्तरे देशे कोविड रोगिणां स्वस्थतायाः प्रतिशतता प्रवर्ध्य 96.94% संवृत्ता इति वार्ताः।